नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीं विसर्गसन्धि प्रकरणं वयं पठन्तः स्म पठामः स्म इति वक्तव्यं क्षम्यतां। तत्र विसर्गस्य अष्ट आदेशाः तत्र वक्तव्याः अथवा भवन्ति इति कृत्वा मया उक्तं। तत्र विसर्गस्य सकारादेशः, ततः विसर्गस्य रकार एव भवति, तृतीयः विसर्गस्य कुत्रचित् उत्वं भवति, कुत्रचित् विसर्गस्य यकारो भूत्वा लोपः भवति, चतुर्थः पञ्चमः विसर्गस्य पुरतः यदि ककारः खकारः पकारः फकारः आगच्छति चेत् क्रमेण जिह्वामूलीयः उपध्मानीयः इति एकः आदेशः प्रकारः। ततः विसर्गस्य अग्रे रकार इत्यादिकं भवति चेत् उभयत्र यदि रकारः अस्ति चेत् एकस्य रकारस्य लोपः, विसर्गस्य पुरतः कुत्रचित् विसर्ग एव भवति, सत्वशत्वम् एव भवति इति कृत्वा अष्ट आदेशाः मया उक्ताः। तेषु मुख्यत्वेन अद्य किं कुर्मः, साक्षात् लघुसिद्धान्तकौमुदीक्रमेण पठनं वयं श्व आरभ्य कुर्मः। अद्य अहं किं करोमि, विसर्गस्य स्थाने यदा सकारादेशः भवति विसर्जनीयस्य सः इति सूत्रेण, तदा विसर्गानन्तरं सकार आदेशानन्तरं तस्य सकारादेशस्य चत्वारः अपवादाः भवन्ति। तन्मुख्यत्वेन ज्ञातव्यं। कथं विसर्गस्य पुरतः किं किं भवति तच्चिन्तनीयं। प्रथमतः विसर्गस्य पुरतः किं भवितुम् अर्हति, either there are going to be swaraj or vowels and स्वर और व्यंजन, swaraj, all kind of vowels and vyanjanas, right? And again vyanjanas are divided into two parts, mrudu vyanjana, kathora vyanjana. So we can put swara plus mrudu vyanjana together and we are going to put karkasha or hard consonants or kathora vyanjana in another part. So whenever there is a khar naam kathora vyanjana, there are some changes. So let's begin with khar part. Okay, kathora vyanjana. I will show this slide. This part we had seen, this one also, this one also. Okay, this is main part now. Let's understand. Visarga changes into sakara first. Then there are some apavad of that sakara. These are अपवादात्मक अग्रिमाः नियमाः अपवादात्मकः सन्ति कस्य सकारस्य कृते। एकदा विसर्गस्य सकारः भवति किन्तु सकारानन्तरं कुत्रचित् तस्य सकारस्य अपवादात्मकः तत्र कुप्पु अकपु च इति सूत्रेण तत्र अक् अख् इति भवति, तत्क्रमेण पश्यामः। किन्तु सः विसर्गः कथम् आयाति इति कृत्वा मया पूर्वमेव उक्तमासीत्, तत्र ऋत्वं भवति। अयं रेपः रेफान्तशब्दात् आगच्छति एकः प्रकारः, ऋत्व आदेशेन अपि आगच्छति इति द्वितीयः। अत्र अयं ऋकारः कुतः आगच्छति, अयं तु साक्षात् कुत्रचित् भवति एव, यथा अव्ययेषु अस्माभिः दृष्टं पुनर् अन्तर् इत्यादिकम्, अथवा हे मातर् हे पितर्, तत्र तु साक्षात् भवति, तत्र आदेशरूपेण कदापि नागच्छति, तत्र अस्ति एव यथा अस्ति तथा। किन्तु अत्र अयं ऋकारः आगच्छति, तस्य कृते एकं सूत्रमस्ति, ससजुषो रुः इति सूत्रं। विसर्गसन्धिप्रकरणे लघुसिद्धान्तकौमुदौ अपि तत्र वर्तते। यदा क्रम फॉलो कुर्मः तदा तस्य आधिक्येन विचारः करिष्यते। इतोपि अहम् एतेषां विषये सर्वेषां सूत्राणां अद्य यद्यद् वदिष्यामि तेषां विवरणम् अहं दास्यामि। ससजुषो रुः, तेन किं भवति, पदान्तसकारस्य रुः भवति। रुः भवति नाम किं भवति, रकार एव अवशिष्यते।
तत्र रुः इति प्रथमान्तं रूपं प्रथमान्तं यद् भवति तद् आदेशरूपेण सर्वदैव तिष्ठति। नाम किम्? अत्र केवल रकार अवशिष्यते, रकारस्य रकारः भवति इति अर्थः। अधुना रकारः अभूत्, रकारात् अनन्तरम् अग्रिमं सोपानं किम्? नेक्स्ट स्टेप किम् इति चेत् खरवसानयोर्विसर्जनीयः। एतत् सूत्रम् अपि अस्माभिः पठितम्। अस्य कः अर्थः? खरि परे सति अथवा अवसाने, अवसाने नाम अन्ते, पदस्य अन्ते, अथवा तस्य अग्रे यदि किमपि नास्ति चेत् रकारस्य किं भवति? विसर्जनीयः इति अर्थः अस्माभिः हल् सन्धि प्रकरणे पठितः। अस्य सूत्रस्य अर्थः पठितः। सकारस्य रकारः भवति, रकारस्य विसर्गः भवति। सकारस्य ऋत्वकरणार्थं रकारकरणार्थं सूत्रमासीत् ससजुषुरुः। रकारस्य विसर्गकरणार्थं सूत्रमस्ति खरवसानयोर्विसर्जनीयः। एतावत् स्पष्टम्। अधुना अग्रे अस्माभिः किं पठिष्यते तत् अपवादात्मकं तद् वदामि। विसर्गस्य अधुना सकारः भविष्यति कदा? खर प्रत्यय परे सति। विसर्जनीयस्य सः निमित्तं किं? खरी। खरी नाम किं? सर्वेपि कठोरवर्णाः, कठोरव्यञ्जनानि, सर्वाणि कठोरव्यञ्जनानि यदि अग्रे भवन्ति, कस्य अग्रे? विसर्गस्य अग्रे, तदा सर्वदा एव किं भवति? विसर्गस्य सकारादेशः भवति इति अर्थः। एतावता यदि स्पष्टं चेत् वदन्तु आम् इति कृत्वा। ततः अनन्तरं वयं सर्वदा एव सकारः भवति वा चेत् तस्मिन् विषये उच्यते न। अयं तु वस्तुतः पाणिनिवर्यः किं करोति? ते सर्वदा उत्सर्ग अपवाद नियमं फॉलो कुर्वन्ति। नाम किम्? उत्सर्ग नाम मया पूर्वमेव उक्तं, सामान्य नियमः तस्य अपवाद नियमः। उत्सर्ग इत्यस्य सामान्य इति अर्थः। ते सर्वदा एव यदा वयम् अवगच्छामः तदा सर्वदा सामान्य नियमम् अवगच्छामः। तद् अनन्तरं तस्य अपवादः किं किं भवति तद् ज्ञातव्यम्। कॉमन सूत्र, then there are some exceptions, that is called utsarga apavada. Now whenever there is a khar pratyahara in front of visarga, there is going to be sakaradesha. This is common sutra, this is common rule. Okay, but if that visarga is followed by ka, kha or pa, pha, again ka and kha, pa and pha comes under khar pratyahara only. But whenever visarga is there followed by ka, kha or pa, pha, that same visarga will not change into sakara. It is going to change into either akh नाम जिह्वामूलीय अथवा उपध्मानीय. In there are again vikalpena. That sutra says chat visargah नाम किम? In one paksha, in one part, there will be either juhvamuliyah or in another part there will be visarga. Similarly, there will be upadmaniya dash or slash visarga in similar way. Ardha visarga sadrusha there can be ka or kha, pa or pha. In another paksha there will be visarga. That is apavada. Apavada of what? Sakarasya apavada. Sakara will not happen. There will be juhvamuliya or upadmaniya visarga. In another paksha, visarga will remain as it is. Okay. Another now. This was second, and it happens. We have seen this sutra also. Kupuho ak apaucha. Up to this, sasajushuruhu karavasaniyor visarja we had already seen. Visarjaniyasya saha we have already seen. And kupuho ak apaucha we have already seen. Now there is some exception sutra that we are going to see in next slides. Okay, sharpare visarjaniyah. Now you have to understand what is shar. Sha, sha. Again this
all three sakaras. all sakara. Sakara, correct. Now these are also hard consonants. But what this sutra says, विसर्जनीयस्य सह kada खरी पर्यसति. Again, samanya niyam. But if, even though there is a khar pratyahara, but if that visarga is followed by either sha, sa, then visarga is not going to change into sakara. It is going to change into visarga eva. Shar pare visarjaniya eva. इति एकः नियमः. सूत्रद्वयं वस्तुतः अत्र कार्यरतं भवति. एकस्मिन् पक्षे विसर्ग एव भवति अथवा वा शरी विकल्पेन शरी पर्यसति. विसर्गस्य किं भवति? विसर्ग एव भवति अथवा अग्रिमं कार्यं भवति विसर्गस्य. स चकारः च वर्ग अस्ति चेत् तस्य च्युत्वं भवति, शकारः आगच्छति. यथा रामश्चिनोति. तस्य पुरतः किं वर्तते तस्य उपरि वयम् अस्यापि सम्यक्तया विचारं करिष्यामः. एतत्तु इंट्रोडक्शन एव इति कृत्वा अवगम्यते चेत् उचितमेव, नास्ति चेत् पुनः पश्यामः यावन्न अवगम्यते. अस्तु, तृतीयः अपवादः. अधुना चतुर्थः अपवादः. तत्र विशेषसूत्राणि वर्तन्ते. लघुसिद्धान्तकौमुदौ इदं सूत्रमपि नास्ति शर्परे विसर्जनीयस्य, किन्तु आधिक्येन पठनीयम् इति कृत्वा मया उच्यते अत्र. तथा अन्यानि अपि सूत्राणि सन्ति, तेषां केवलानि उदाहरणानि पश्यामः. तेषां सूत्राणां दर्शनं प्रदर्शनम् अहं करिष्यामि, किन्तु लघुसिद्धान्तकौमुदौ तानि सूत्राणि न सन्ति इति कृत्वा वयं त्यक्ष्यामः. यतोहि तत्र 20 सूत्राणि भवन्ति ऐ गेस्. आम्, सर्वाणि अध्येतुं न शक्यन्ते खलु इति कृत्वा. किन्तु अपवादः कथं भवति? तस्य कृते सत्व षत्व उदाहरणद्वयम् एव वदामि. यशस्काम्यति. तत्र यदा कुत्रचित् काम्यति यदि शब्दः अग्रे भवति, क्रियापदम् अग्रे भवति, तदा विसर्गस्य सत्वं भवति इति अर्थः. विसर्गस्य सकारादेशः भवति इति अर्थः. यशस्काम्यति. तस्य कृते विशिष्टं सूत्रमपि अस्ति. तत्र कुप्वो अक् अपौः अपौ च इति सूत्रं तत्र न प्रवर्तते, यद्यपि काम्यति इत्यत्र ककारः अस्ति. सत्वादेशः अस्य अपवादः भवति इति अर्थः. तथैव शत्वविषये सजुष् इति कश्चन शब्दविशेषः वर्तते. सजुष् इत्यस्य अर्थः भवति मित्रं, फ्रेंड. तथा एकम् अपरं तस्मिन् विषये अपि अहं वदिष्यामि. शत्व इत्यस्य कृते अन्यद् उदाहरणं किं पठितमासीत् अस्माभिः? यशस्काम्यति. पुनः किम् आसीत्? धातुषष्ठः इति एकम्. अहं तस्य प्रदर्शनं करिष्यामि, अधुना न स्मर्यते मया. अस्तु, प्रथमं सूत्रं यत् क्रमेण अत्र मया प्रदर्शितम्, इदं सूत्रम् अधुना प्रथमं तस्य अर्थं वदिष्यामि. ततः अनन्तरं खरवसानयोर्विसर्जन तस्य अर्थप्रतिपादनं करिष्यामि. ततः विसर्जनीयस्य सह अनेन क्रमेण अधुना अहम् अग्रे सरामि. प्रथमं सूत्रम् अस्ति ससजुषोरुः इति सूत्रम्. इदं पुनः अहं लघुसिद्धान्तक्रमम् अधुना न फॉलो करोमि, अग्रिमायां कक्षायाम् अहं करिष्यामि. अस्तु, पदान्तस्य सस्य सजुषस्य रूः स्यात्. सजुषः च रूः स्यात् इति वक्तव्यम्. पुनः पदस्य इत्यस्मिन् अधिकारे पूर्वत्रसिद्धम् इत्यस्मिन् अधिकारे इदं सूत्रम् आगच्छति. तस्य अर्थः कथं? बहु सरलः. यदि पदान्ते सकारः वर्तते, पदान्ते सकारः वर्तते चेत् तस्य सकारस्य किं भवति? ऋत्वं भवति इत्येव अर्थः. इति एकः अर्थः. एवम् अर्थः कर्तव्यः. पदान्तस्य सस्य रूः स्यात्. इदं पदं त्यजामः. पदान्तस्य सस्य रूः स्यात्. अस्यैव मुख्यत्वेन उपयोगः. किन्तु तैः एकं विशिष्टम् उदाहरणम् अपि तत्र प्रतिपाद्यते. एकः विशिष्टः शब्दः अस्ति सजूष्. सजुष् इति शब्दः. तस्य अन्ते सकारः न भवति, तस्य अन्ते मूर्धन्यषकारः भवति. तस्य मूर्धन्यषकारस्य अपि किं भवति?
ऋत्वं भवति इति अर्थः। पदान्तसस्य इति एकः प्रकारः। पदान्ते बहवः शब्दाः भवन्ति, हरिस्, रामस्, गुरुस् इत्यादिकं सर्वं ज्ञातव्यम्। यदा यदा पदान्त कश्चन शब्द आयाति सकारान्त, तदा तदा तस्य अनन्तरं किं कुर्मः, रकारः कुर्मः इति अर्थः। अस्य सूत्रस्य एवमेव अर्थः, बहु सरलं। प्रथमं सोपानं विसर्गसन्धौ। यदा कुत्रचित् विसर्गसन्धिप्रकारं कुर्मः, विसर्गसन्धिप्रकारे प्रथमं रूपं सकारसहितं भवति। वयं यद्यपि लिखामः हरिः, विसर्गसहितं लिखामः, किन्तु प्रक्रिया यदा कुर्मः तदा हरिस्, गुरुस्, रामस् इति प्रथमं रूपं, ततः कार्यम् आरभ्यते। प्रथमं कार्यं भविष्यति ससजुषुरुः, ऋत्वं प्रथमं कार्यं भवति इति मम अभिप्रायः। अवगतं? सजुष् इति अपरः शब्दः, तस्य अपि षकारस्य ऋत्वं भवति इति अर्थः। एवं स्पष्टं? रकारानन्तरं तत्र विसर्गः भविष्यति, तस्मिन् विषये वदिष्यामि। सूत्रार्थः स्पष्टः खलु सर्वेषाम्? अग्रे अहमेकं पृच्छामि वा? आम्, पृच्छतु। जुष्टसन्धि वयं जष्ट्व अपठं। जष्ट्वसन्धि, जस्त्व न, जष्ट्व जुष्ट्व सन्धि वयम् अपठं। तत्र हरिष् सकारस्य शकार अभवत्, हरिष्येते हरिष्येते। हरिष्यति, समीचीनं। एतत् मतलब मीन्स ह्याच्यामध्ये हरिष्येते सकारस्य शकार भविष्यति, आदेश भविष्यति। इदानीं हरिर्ष्येते, इदानीम् एवं भवेत् वा? अधुना एकवारं मया एतत् स्लैड् किमर्थं स्थापितं तद्विषये किञ्चित् वस्तुतः स्लैड् द्वयं निर्मितं मया, ससजुषुरुः इति। इदं सूत्रं जष्ट्वसन्धेः अपवादं पश्यन्तु। अत्र मया स्लैड् हैड् कृत्वा स्थापिता, किन्तु अत्र किं लिखितमासीत् तद् प्रदर्शयामि। जष्ट्वं बाधित्वा ऋत्वं विधीयते। नाम किम्? इदं सूत्रं जष्ट्व अपवादं करोति। सम्यक् भवत्या सम्यक् तत् स्मृतं। यदि न स्मर्यते स्म चेत् अहं साक्षात् इतः अग्रे गच्छामि स्म। वस्तुतः किं भवति, पुनः वदिष्यामि तस्मिन् विषये। किं भवति अत्र पदान्तसस्य प्रथमं कार्यं विसर्गसन्धौ किं भवति तत् प्रथमतया ज्ञातव्यं। विसर्गसन्धौ मेन रूपम् अस्ति हरिस् अथवा रामस्, किमपि स्वीकुर्मः। अस्तु, तस्य सकारस्य प्रथमतया सर्वदा कार्यं भवति ऋत्वं। ऋत्वानन्तरम् अपि तत्र रूपसिद्धिः न जाता। अधुना पश्यन्तु, मया किम् उक्तमासीत्, रकारात् परं यदि खर प्रत्याहारः आगच्छति चेत् खरवसानयोर विसर्जनीयः, मतलब क्या हो जाएगा, वहाँ विसर्ग आ जाएगा। अभी विसर्ग के आगे यदि खर प्रत्याहार का कोई आता है या श कोई आता है तो उसके बाद क्या हो जाता है, उसका रकार का विसर्ग हो गया, इतना समझो। विसर्ग होने के बाद भी कार्य समाप्त नहीं होता। वो क्रम से उस क्रम फॉलो करते जाएंगे हम, जब तक ये हरि ही शेते का हरिष्येते जब तक नहीं बन जाता तब तक वो नियम हम फॉलो करेंगे। लेकिन ये अपवाद कैसे होता है मैं बताता हूँ। अभी अपवाद का मीनिंग क्या होता है, जो निरवकाशम अब अपवादस्य बीजम, यदि यहाँ भी हम जष्ट्व कर देंगे ना तो इसको कभी भी अवकाश ही नहीं मिलेगा। इसलिए ये वाला जो सूत्र है ना, ससुजुषुरुः, ये क्या हो जाता है, उस जष्ट्व संधि का अपवाद हो जाता है। यदि हम हर एक जगह पे उस सकार का जष्ट्व करने लग जाते हैं, च्युत्व करने लग जाते हैं, तो हमारी यहाँ रूप सिद्धि नहीं होगी। इसके कारण ये वाला जो सूत्र है ना, पदांत ससजुषुरुः, ये वाला सूत्र अपवाद सूत्र है जष्ट्व का। इतना ही ध्यान में रखिएगा, फिलहाल तो इतना ही ध्यान में रखिएगा। ठीक, कहाँ थे हम, सजुष। तो इतना सिंपल है। यदि पद के अंत में सकार है, उसका पहला कार्य क्या करेंगे,
रकार कर देंगे। इतना ही। पदांत तो कोई भी शब्द हो, लेकिन सजुष शब्द संबंधी शकार होता है, मूर्धन्य शकार, उसका भी रकार हो जाता है। ऐसा इस सूत्र का अर्थ है। ठीक है, अग्रे सरामः। तथैव अत्र मया तथैव स्थापितं कोऽपि शब्दः रामासीति द्वितीयान्त बहुवचनं तस्यापि रामारीति भवति, अनन्तरं विसर्गः भवति अग्रिमेण सूत्रेण। रामैः इति रूपं साधयामः, किन्तु स्टेप् किं, तस्य सकार एव पूर्वं, ततः अनन्तरं तस्य अनेन सूत्रेण रकारः भवति। तथैव पठतः इति पठति पठतः इति रूपं, तत्रापि सर्वदा सकार एव भवति, सकारस्य अनन्तरं ऋत्वं भवति, अग्रिमं सूत्रं पठिष्यति तेन विसर्गः भवति। अत्रापि तथैव स्थितिः। मनस् मनस् इत्यस्य रकारः भवति मनर्, ततः अग्रिमं सूत्रं वर्तते। अग्रिमं सूत्रं किं वदति पश्यामः। ससजुषरुः इत्यनेन क्रमः एवं भवति, रामैस् रामैर्। हाँ, अतः अनन्तरम् अधुना एकं स्लैड् अग्रिमायां स्लैड् मध्ये अग्रिमे स्लैडे अस्ति इति कृत्वा वदामि। अत्र तु उदाहरणं प्रतिपादयामि। रामैस् एव इति उदाहरणं। रामैस् एव, यदि तत्र पदान्त रामैस् शब्दः वर्तते, तस्य रामैरिति भवति। रामैरिति रूपानन्तरं तत्र यदि एव इति शब्दः आगच्छति, तदा तत्र किमपि सन्धिकार्यं न भवति, सः रकारः तथैव अवशिष्यते इति अर्थः। यदि रकारस्य अनन्तरं यदि कोऽपि स्वरः आगच्छति अथवा मृदुव्यञ्जनम् आगच्छति चेत् सः रकारः तथैव अवशिष्यति, स्वर तथा मृदुव्यञ्जनम् इति विशिष्टं। किन्तु अस्माभिः अधुना खर प्रत्याहार विषये दृश्यते इति कृत्वा पुनः तस्य उदाहरणम् अहं दर्शयिष्यामि। एतत्तु अस्य एव रेफस्य सन्धिकार्यं नास्ति इति कृत्वा तदेव उदाहरणम् अहं कण्टिन्यू कुर्वन् अस्मि। अत्र यदि विसर्गस्य रकारः कृतः, रकारात् अनन्तरं यदि स्वरः आगच्छति चेत् सः रकारः तथैव अवशिष्यते इति। सरलं वर्तते एतत्। पाणिनीयदृष्ट्या तत्र सन्धिकार्यं नास्ति, सन्धिः नास्ति। रकारात् अनन्तरं तत्र किमपि न भवति यदि स्वराः अग्रे विद्यन्ते इति अर्थः। इदं सूत्रम् अधुना रकारात् अनन्तरम् इदं सूत्रं प्रवर्तते। खरवसानयोर्विसर्जनीयः, हल् सन्धि प्रकरणे पठितमेव पूर्वमेव, तस्य अर्थम् अपि भवन्तः जानन्ति। खरि अवसाने च पदान्तरेफस्य विसर्गः। पदान्तरेफस्य किं भवति, विसर्ग आदेशः भवति। निमित्तं किम्, ऐदर् खर् और अवसान। उदाहरणं पश्यामः। एतत्तु मास्तु। हरिष्येते इत्यस्य ससजुषरुः इत्यनेन हरिर् शेते इति अभूत्। अधुना तस्य रकारः पदान्ते अस्ति, हरि इति शब्दस्य सुबन्तं सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा वर्तते इति कृत्वा सः पदस्य अन्ते वर्तते। पदान्तरेफस्य विसर्गः भवति कदा, खर प्रत्याहार नाम हार्ड कॉन्सोनेंट यदि परे वर्तते चेत् तस्य किं भवति, विसर्गः भवति। विसर्गः कृतः, इतोपि रूपं न, अन्तिमं रूपं न सिद्धं। अन्यानि उदाहरणानि पुनः एवमेव अवगन्तव्यानि। रामस् इति पदान्तशब्दः, तस्य अनन्तरं यदि किमपि नागच्छति, नाम किम्, अत्र सकारानन्तरं यदि अवसानः भवति, नाम किमपि वर्ण किमपि व्यञ्जनम् अग्रे नागच्छति, कोऽपि वर्णः अग्रे नास्ति चेत् सः अवकाशः अथवा अवसान इति नाम्ना ज्ञायते। पदान्ते सकारः अस्ति, ततः अवसानः अस्ति। अवसाने यदि सकारः अस्ति चेत् तस्य सकारस्य किं भवति, रकारः भवति। बाय ससजुषोरुः। तस्य रकारस्य अनेन सूत्रेण किं करणीयं, विसर्गः करणीयः। पदान्त रेफस्य विसर्गः भवति इति अर्थः। कदा, अत्र अवसाने इति ज्ञातव्यम्। अस्मिन् उदाहरणे खरि इति ज्ञातम्, अस्मिन् उदाहरणे अवसाने इति ज्ञातम्। तस्यैव द्वित्राणि उदाहरणानि पुनः अत्र स्थापयामि। यथा पठतः इति रूपं साधयामः, किन्तु कथं भवति, पठतस्, ततः सकारस्य ऋत्वं, तस्य रकारस्य अनन्तरं किमपि वर्णः नास्ति, नाम किम्, अवसाने वर्तते रकारः,
इति कृत्वा अवसाने रकारस्य विसर्गः भवति इति अर्थः। विसर्गः कृतः पठतः इति रूपं जातं, ततः पुनर् इति अव्ययम्, अवसाने रकारः अस्ति इति कृत्वा तस्य साक्षात् विसर्गः भवति इति अर्थः। एतत् सरलं खरवसानयोर्विसर्जनीयः। अग्रिमम् अधुना अत्र हरीर् इत्यस्य हरिः कृतः, ततः शेते इति। अधुना अस्य किं भवति, अस्य का स्थितिः अग्रिमा इति कृत्वा अग्रिमं सूत्रं विसर्जनीयस्य सः खरि परे सति विसर्जनीयस्य सकारः भवति। खरि परे सति विसर्जनीयस्य सकारः। क्रमः एवमेव रोरि रः इति षष्ठ्यन्तं रेफस्येदि पदं कुतः आगतं, विसर्जनीयस्य पदम् इति कुतः आगतम् इत्यादिकं चिन्तनीयश्चेत् विसर्जनीयस्य स इति साक्षात् सूत्रे अस्ति। खरि इति पदं खरवसानयोर्विसर्जनीयः, इदं खरि पदम् एतस्मात् सूत्रात् आगच्छति। अस्तु, अग्रे उदाहरणं किं किम् आसीत्, रामस् तत्र, तस्य सकारस्य किं भवति, रामर् इति ससजुषोरुः ऋत्वं भवति। ततः खरवसानयोर्विसर्जनीयः, तेन सूत्रेण विसर्गः अपि कृतः। तस्य विसर्गस्य अनन्तरं यदि खर प्रत्याहारः अस्ति चेत् तत्र किं भवति, तस्य विसर्जनीयस्य सकारः भवति इति अर्थः अस्य सूत्रस्य। चेत् स्टेप् पश्यन्तु, ससजुषोरुः इत्यनेन ऋत्वं, ऋत्वानन्तरं तस्य विसर्जनीयस्य सः इत्यनेन अपि किं भवितुमर्हति, सकारः भवितुमर्हति। ततः अनन्तरं क्रमेण यदि फॉलो कुर्मः, ससजुषोरुः ऋत्वं करणानन्तरं तस्य रकारस्य खरवसानयोर्विसर्जनीयः, ततः अनन्तरं विसर्जनीयस्य सः इति क्रमेण भवन्ति। प्रथमं ऋत्वं बाय ससजुषोरुः, तस्य ऋकारस्य विसर्गः बाय खरवसानयोर्विसर्जनीयः, अरे ततः अनेन सूत्रेण सकारः भवति। अधुना सकारानन्तरं तत्र किं भवति तस्मिन् विषये अपि पठिष्यामः। रामाः तिष्ठन्ति, रामास्तिष्ठन्ति, प्रक्रिया समानमेव। रामास् इति द्वितीया बहुवचनान्तरूपं, तस्य ऋत्वं भवति रामार् तिष्ठन्ति, रकारः कृतः बाय ससजुषोरुः, ततः ऋकारस्य विसर्ग भवति बाय खरवसानयोर्विसर्जनीयः, रामाः तिष्ठन्ति। ततः अनन्तरम् अनेन सूत्रेण किं भवति, विसर्जनीयस्य सः यदि अग्रे खर प्रत्याहारस्य कश्चन वर्ण अस्ति चेत् तस्य सकारः भवति। रामास् तिष्ठन्ति आरभ्यते रामास् इत्यनेन, किन्तु मध्ये तस्य ऋत्वम् अपि भवति, तस्य पुनः विसर्गः अपि भवति, पुनः अधुना अनेन सूत्रेण सकारः भवति चेत् अयं सकारः कुतः आगतः आसीत्, मया पूर्वमेव उक्तं। पदान्त यदा यदा संधिकार्यम् आरभ्यते तत्र रामः यदि वयं रूपं चालयामः, रामः यद्यपि दृश्यते किन्तु प्रथमं सोपानम् अस्ति रामास्, हरीस्, गुरुस् इत्यादिकं, तत् फॉलो कर्तव्यं क्रियायां, प्रक्रियादशायां। चेत् अत्रापि रामास् इति प्रक्रियादशान्त प्रथमान्तं रूपं नाम प्रथमस्थितिमध्ये एवं रूपं भवति रामास्, ततः तस्य ऋत्वं भवति, ततः तस्य विसर्गः, ततः तस्य पुनः सकारः अनेन सूत्रेण। अत्र सकारः कृतः इति चिन्तयन्तु। रामैस् इति आसीत्, तस्य ऋत्वं कृतं ससजुषुरुः रामैर् च, ततः विसर्गः खरवसानयोर्विसर्जनीयः, तेन विसर्गः कृतः आसीत् रामैः च इति कृत्वा पुनः अनेन सूत्रेण रामैस् च इति भवति। ततः अनन्तरं पुनः कार्यादिकं भवति एव, श्चुत्वं भवति। भवत्या पृष्टं खलु कथं भवति, अनेन सूत्रेण सकारः कृतः, सकारात् अनन्तरं यदि सकार च वर्गयोः तत्र संयोगः अस्ति चेत् श्चुत्वं भवति। नाम सकारः शकार्य मध्ये प्रवर्तते, शकारात् अनन्तरं यदि तत्र सकारात् अनन्तरं यदि तत्र ट वर्गः अस्ति चेत् ष्टुत्वं भवति, ष्टुनाष्टुः इति सूत्रेण। तद् भवत्या पठितमेव, उदाहरणम् एकं स्थापितं तथैव मया। रामैस्, क्षम्यतां, रामस् टीकते, तत्र सकारः कथम् आगतः भवन्तः अधुना जानन्ति। ऋत्वं भवति प्रथमतः रामस्,
सकारस्य ऋत्वं भवति ससुजुषुरुः, ततः विसर्गः भवति द्वितीयं सोपानं, रामः टीकते, ततः खरवस विसर्जनीयस्य सः अनेन सूत्रेण रामस्टिकति इति तृतीयं, ततः अनन्तरं तस्य सकारस्य ष्टुत्वम् इति प्रक्रिया। क्षम्यताम्. Whenever we have to do this prakar of sandhis, do we have to do rutvam must or it's optional? Must. It is must. Must. First step is there would be sakar always. Yeah. But we cannot do sakar directly. Directly we cannot. There is no sutra directly. Okay. Right? So that's why we have to follow all this krama, etc. There would be first sakara, sakarasya rutvam, rutvasya sakarah, rutvasya visargah, visargasya sakarah bhavati यदि खर प्रत्याहार परिवर्तन, ततः अनन्तरं ष्टुत्वं श्चुत्वम् इत्यादिकम् अथवा उपध्मानीय जिह्वामूलीय तद्विकल्पेन भवति. पश्यामः अधुना. कति निमेषाः अवशिष्टाः? 6 निमेषाः. अपवादात्मकसूत्राणि शीघ्रं वदामि. अस्तु. शरपरे विसर्जनीयः इति प्रथमम् अपवादम्. अधुना किम् अभूत्? सकारः अस्ति, केन सूत्रेण? विसर्जनीयस्य सः इति सूत्रेण सकारः अस्ति इति चिन्तयन्तु. सकारस्य अनन्तरं खर प्रत्याहार मध्ये विद्यमानाः ये वर्णाः, तेषु यदि श ष स यदि अस्ति चेत् किं भवति? विसर्गस्य विसर्ग एव भवति इति अर्थः. इदं सूत्रं किं वदति? विसर्जनीयस्य विसर्ग एव भवति, किन्तु कदा? शर परे खरि परे सति. नाम खर वर्णः तत्र स्यात्, तत्र भवेदेव, किन्तु खर प्रत्याहारानन्तरं नाम कठोर वर्णानन्तरं तत्र शर प्रत्याहारस्थ कश्चन वर्णः भवेत्. कथं ज्ञातव्यं? क्ष इति शब्दः क्ष इति संयुक्ताक्षरं कथं भवति? क प्लस मूर्धन्यषकारः. अधुना पश्यन्तु, क इति खर मध्ये आगच्छति वा? आगच्छति. क ख आगच्छति. ततः अनन्तरं मूर्धन्यषकारः शर प्रत्याहारे भवति वा? श ष स इति कृत्वा अस्माभिः यत् कंडीशन अपेक्षते तत् कंडीशन अत्र प्राप्तं. किं? तत्र विसर्ग सकारः आसीत्, सकारस्य अनन्तरं पुनः विसर्गः अस्ति इति चिन्तयन्तु. विसर्गस्य अनन्तरं यदि ककारः अस्ति, नाम खर प्रत्याहारस्थ कश्चन वर्णः अस्ति, तत् खर प्रत्याहारे यदि शर प्रत्याहारस्थ कश्चन वर्णः संयुक्तः चेत् तत्र किं भवति? विसर्गस्य विसर्ग एव करणीयः, विसर्गस्य सकारः न भवति. नाम तत्र विसर्जनीयस्य सः इति सामान्यं सूत्रं प्राप्तमासीत्, तस्य अपवादात्मकम् इदं सूत्रम् अस्ति इति चिन्तयन्तु. उदाहरणं तथैव तत्र उच्चारणमपि इदं सूत्रं वस्तुतः कुप्वोः अक् अपौ च तत् सूत्रम् अस्ति खलु, तस्य अपवादं करोति. यद्यपि तत्र ककारः अग्रे वर्तते, किन्तु तत्र अयं जिह्वामूलीयः विसर्गः अत्र न, सामान्य विसर्ग एव अस्ति इति अर्थः. तत्र उच्चारणमपि क्षमः क्षामः इति न कुर्मः. तथैव इदं सूत्रम् इदमपि कथं पठ्यते? समदुःख सुखः क्षमि एवं पठ्यते. समदुःख सुखः क्षमि एवं कदापि न पठामः. कस्मात्? तत्र कुप्वोः अकपौ च न प्राप्नोति इति कृत्वा तत्र जिह्वामूलीयः विसर्ग न भवति. विसर्गस्य पुरतः यदि क्ष आगच्छति चेत् तत्र जिह्वामूलीयः विसर्गः न भवति इति तात्पर्यम् इति अभिप्रायः. अवगतं? सरलं वर्तते. निमेषत्रयम् इतोपि अवशिष्टाः. अन्यद् उदाहरणम् एकं. चन्द्रः क्षीणः एवमेव वदामः. चन्द्रक्षीणः एवं कदापि न उच्चारयामः. चन्द्रः क्षीणः. कस्मात्? तत्रापि विसर्गः अस्ति, विसर्गानन्तरं ककारः अस्ति. ककारानन्तरं किम् अपेक्षते? शकार प्रत्याहारस्थ कश्चन वर्णः अपेक्षितः आसीत् इति कृत्वा अत्र षकारः लब्धः इति कृत्वा विसर्गस्य विसर्जनीयस्य विसर्ग एव, नाम किं? विसर्गस्य विसर्ग एव तिष्ठति, तत्र जिह्वामूलीयः विसर्गः न भवति इति अर्थः. सरलम्. अग्रे सरामि. अन्यदुदाहरणं तत्र एवमपि भवति. तकारात् अनन्तरं सकार त इति खर प्रत्याहारस्थ, सकार इति शर प्रत्याहारस्थ. अत्रापि कः सरुः इति एकम् उदाहरणं.
कः नाम भू सरु इत्यस्य अर्थ भवति खड्गमूर्तिः। खड्गमूर्ति नाम वो तलवार जिसमें रहती है ना उसको क्या बोलते हैं? कोश बोलते हैं ना, कोश या क्या बोलते हैं उसको, जहाँ तलवार रखते हैं। मैन बोलते हैं, मैन। मैन, हाँ वो तो इंग्लिश शब्द हो गया, मराठी में मुझे याद नहीं आ रहा है। सरु उसके लिए ये वाला शब्द है। और दूसरा शब्द है संस्कृत वाला कोश, मैन, इसको याद रखना, ठीक है। ऐसा एक ही शब्द मिलेगा आपको जिसमें सकार और सकार आ जाएगा एक साथ, ठीक है, ओके। तो वहां भी आपको जिह्वामूलीय या दूसरा वाला विसर्ग नहीं, वो वैसा का वैसा रहने वाला है, ऐसा मैं उस उदाहरण से बता रहा था। अगला, ये सारे अपवाद पढ़ नहीं पाएंगे। वाशरी एक बता देता हूँ, अगली कक्षा में पढ़ लेंगे। वाशरी, शरी विसर्गस्य विसर्ग। अभी देखो, अभी पिछले सूत्र में उन्होंने क्या बोला था एक बार समझ लीजिएगा। इस सूत्र में खर प्रत्याहार के बाद शर प्रत्याहार बोला था उन्होंने। खर प्रत्याहार मतलब कठोर वर्ण होना चाहिए, उसके बाद सपोर्ट करने वाला उनको क्या होना चाहिए? शर प्रत्याहार। तीनों में से एक, श में से कोई होना चाहिए। अगला वाला सूत्र क्या बोलता है? वाशरी मतलब क्या? अभी इसमें शर प्रत्याहार ही आगे हो तो, उदाहरण बहुत सिंपल है, देखो विसर्ग होना चाहिए पदांत, उसके आगे शर प्रत्याहार में यदि कोई शर प्रत्याहार का कोई वर्ण आता है तो विसर्ग का विसर्ग विकल्प से होगा। वा इति कथनेन विकल्पे पश्यन्तु अधुना। हरिः शेते इति स्थितिः अस्माभिः कृता आसीत्। ससजुषोरुः ऋत्वकरणानन्तरं खरवसानयोर्विसर्जनीयः हरिः शेते, तत्र अस्माभिः स्थापितं। ततः अनन्तरं विसर्जनीयस्य सह प्राप्तम् आसीत् सकारकरणार्थं, किन्तु इदं सूत्रं किं वदति? यदि अग्रे शर प्रत्याहारस्थ कश्चन अस्ति चेत् तत्र न भवति, तत्र विसर्गस्य विसर्ग एव भवति इति एकः पक्षः। हरिः शेते इति एकं रूपम्।